ॐ अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ नमः संभवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमस्ते रुद्रमन्यवभूतो तैकवे नमः बहुभ्यामुत ते नमः जाते रुद्रा शिवा तनुरघोरा पापकाशिनी तया नस्तनमासन्तमया गिरिसन्ताभिचाकषीः यामि कुङ्गिरसन्तहस्ते बिभर्गस्तवे शिवां कीर्तितां कुर्मायि गुंसीः पुरखं जगतः शिवेन वचसा त्वा गिरिसाक्षावदामसि यथा नः सर्वमिजगदक्ष्मपुंसमना सत अधिया वोचदधिवक्ता प्रथमो दैव्यो विगगौ अहिंच सर्वाञ्जं